नमस्कारे नमो नमः। मण्डपुष्पा भद्रपुष्पा बालाष्टोत्ताये नमो नमः। मन्त्रिण्यम्बा विजिताभिषेकविष्टोत्ताये नमो नमः। विशुप्रकरणहन्ता बालाहिताये नमो नमः। कामेश्वरामकालोकविष्णुशिवेश्वराय नमो नमः। महागणेशगिन्नादित्य नमो नमः। भण्डारपुष्पा नमो नमः। नारायण नमो नमः। नित्यभक्ताय नमो नमः। श्रीविकाराय नमो नमः। विष्णुपचाय नमो नमः। राष्ट्राय नमो नमः। निरोध्याय नमो नमः। निरोधाय नमो नमः। करिये नमो नमः। शैलसौम्याय नमो नमः। ओम सिद्धये नमो नमः। ओम शुभदाशुप्राय नमो नमः। उद्वशराय नमो नमः। ओम लक्ष्मीये नमो नमः। वसुप्राय नमो नमः। ओम शिवाय नमो नमः। ओम हिरण्यप्रकाराय नमो नमः। ओम सौन्दर्याय नमो नमः। ओम लीलाय नमो नमः। ओम मङ्गलाय नमो नमः। विश्वसिद्धाय नमो नमः। विष्णुभक्त्यै नमो नमः। ओम वसनाक्ष्यै नमो नमः। ओम नारायणसमाशिवाय नमो नमः। ओम नवदुर्गायै नमो नमः। महाकाल्याय नमो नमः। कालदर्शने नमो नमः। ओम देव्यै नमो नमः। ओम सर्वपद्मायै नमो नमः। ओम दुर्गायै नमो नमः। ओम महाकाल्याय नमो नमः। ओम ब्रह्मविष्णुशिवात्मकाय नमो नमः। ओम श्रीकालभरसर्पणे नमो नमः। ओम भुवनेश्वर्यै नमो नमः। अतः श्री लक्ष्मी अष्टोत्तरपूजां समर्पयामि, नमस्करोमि। अतः नमस्ते महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते, नमस्ते गरुडारूढे गोलासुरभयङ्करि, सर्वपापहरे देवी, सर्वज्ञे सर्ववरदे, सर्वदुष्टभयङ्करि, सर्वदुःखहरे देवी। आय नमो नमः। ओम शान्त्याय नमो नमः। ओम सुमेराय नमो नमः। ओम अनागस्ताय नमो नमः। ओम गणिताय नमो नमः। ओम कालरूपाय नमो नमः। ओम कल्पनायकाय नमो नमः। ओम कांताय नमो नमः। कांताय नमो नमः। ओम कांतानुग्रहाय नमो नमः। ओम कार्यकारणभूताय नमो नमः। ओम कामकर्णकाय नमो नमः। ओम कल्पनाय नमो नमः। ओम लीलाविलासाय नमो नमः। ओम अजाय नमो नमः। ओम शैलवृन्द विदुमुक्ताय नमो नमः। ओम बुद्धाय नमो नमः। ओम विश्वप्रसादाय नमो नमः। ओम अन्तर्प्रसरावाध्याय नमो नमः। ओम महेन्द्रप्रसादाय नमो नमः। ओम विजय नमो नमः। ओम देवप्रियाय नमो नमः। पार्वती पतये। हर हर महादेव। गोविंद। गोविंद। मीनाक्षिम पादार गोविंद। गोविंद। ಓಂ ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ ಹೇಳಿ. ಓಂ ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ಓಂ ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ಓಂ ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ನಮೋ ನಮಃ. ಮಹಾದೇವಿ ಮಹಾಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸರಸ್ವತಿ ದೇವಿ ನಮೋ ನಮಃ. ಅಥ ಮೀನಾಕ್ಷಿ ದೇವಿ ರಸಾವಿಷ್ಟ ಪ್ರಾರ್ಥನಾಪೂರ್ವಕ ಲಲಿತಾ ಸಹಸ್ರನಾಮ ಕುಂಕುಮಾರ್ಚನಾಂಚ ಅನ್ಯೋನ್ಯ ಸಹಾಯೇನ ಅದ್ಯ ದಿನೆ ಕರಿಷ್ಯೆ.